नमस्कार विद्यार्थी मित्रांनो. आज आपण ट्रान्झिशनल करिक्युलम मधलं डे 4 ज्याच्यामध्ये आपल्याला वेगवेगळे वर्ड्स जे आहेत जे रेग्युलरली आपण यूज करतो ते समजून घ्यायचे आहेत. जसं कृपया, स्वागतम, धन्यवादः, आवश्यकम, पर्याप्तम, मास्तु, सरलाः कथाः. एक एक समजून घेऊयात. सगळ्यात आधी कृपया. कृपया, प्लीज इंग्लिशमध्ये जे आपण प्लीज म्हणतो ते म्हणजे आपलं संस्कृतमधून कृपया. अर्थात मराठी आणि हिंदीमध्ये पण आपण कृपयाच म्हणतो. इट इज यूज्ड ॲज अ पोलाइट रिक्वेस्ट or to express a please. Example, कृपया मद्गृहम् आगच्छतु. Please come to my home. Please, it is a request. Then swagatam. Swagatam, a term used to greet someone warmly upon their arrival. जर कोणी आपल्याकडे आलं त्याच्या आल्यानंतर आपण त्याचं स्वागत करतो तेव्हा स्वागतम अस्ति. यू आर वेलकम. बघा हिंदू संस्कृतीमध्ये हे एक मॅनर्स म्हटले जातात आणि ते मस्ट तुमच्यामध्ये असलेच पाहिजेत. देन धन्यवादः, थँक्यू. इट इज यूज्ड टू एक्सप्रेस ग्रॅटिट्यूड. भवान धन्यवादः, थँक्यू. अर्थात ज्याला आपण म्हणतो ज्याच्याविषयी तुम्हाला ते त्या ठिकाणी धन्यवादचे भाव म्हणायचे त्याच्याशी तुम्ही ते त्या ठिकाणी बोलू शकता. देन क्षम्यताम, प्लीज फॉरगिव्ह मी, आय एम सॉरी. अ पोलाइट रिक्वेस्ट फॉर फॉरगिवनेस. क्षम्यताम मम दोषः. Yes, accept if your fault. Please forgive me. It is my fault. Yes, always use these words. These are golden words. Golden words. Who win the world who uses golden words. Please forgive me. It is my fault. Kshamyatam mama doshah. I am sorry. Please forgive me. माझ्याने चूक झाली, मला माफ कर. Then आवश्यकम, necessary, referring to something that is essential or needed. आवश्यकम कार्यम करोमि. I am doing the necessary work. वृक्षारोपणम आवश्यकम. किम आवश्यकम? वृक्षारोपणम आवश्यकम. Then पर्याप्तम, sufficient, adequate, enough. एषः भोजनं पर्याप्तम् अस्ति. This food is sufficient, enough, or adequate. Yes, these three words used for paryaptam. Enough, sufficient, and adequate. Then mastu, let it not be, or don't. It is used to negate or express that something should not happen. Mastu dukkha. Mastu dukkham, not dukkha. Let there be no sorry. वृक्षकर्तनं मास्तु. किं मास्तु? वृक्षकर्तनं मास्तु. Then सरलाः कथाः, simple stories, referring to stories that are easy to understand or straightforward. Example, सरलाः कथाः पठामः. We read simple stories. Yes, सरळ समजणाऱ्या अशा स्टोरीज. धन्यवादः. पण त्याच्या आधी आपण एक व्हिडिओ बघूयात ज्याच्यामध्ये आपल्याला हे अजून जास्त त्या ठिकाणी समजून येईल. अष्टांगहृदयम् आवश्यकम्. यथा शीर्षके सूचितं
तथा अद्य आवश्यकं मास्तु पर्याप्तं धन्यवादः स्वागतम् इत्येतेषां पदानां प्रयोगविषये वयं चर्चां कुर्मः। आदौ कानिचन वाक्यानि परिशीलयामः। बालकाः वृक्षारोपणं कुर्वन्ति। वृक्षारोपणम् आवश्यकं। किम् आवश्यकं? वृक्षारोपणम् आवश्यकं। युवकः वृक्षं कर्तयति। वृक्षकर्तनं मास्तु। किं मास्तु? वृक्षकर्तनं मास्तु। भोजनम् आवश्यकम्। अभक्ष्यं मास्तु। इदानीम् आवश्यकं मास्तु इत्यादीनां प्रयोगज्ञानाय एकं सम्भाषणं वयं शृणुमः। अस्य अवलोकनेन आवश्यकं मास्तु पर्याप्तम् इत्यादीनां प्रयोगः कथं भवति इति ज्ञानं वयं प्राप्तुं शक्नुमः। इदं सम्भाषणं पुस्तकापणे प्रचलति। नमस्ते। नमस्ते, स्वागतं। भवतः नाम किं? मम नाम रोहितः। किं पुस्तकम् आवश्यकं? मम आयुर्वेदपुस्तकम् आवश्यकम्। आयुर्वेदकपाटिका तत्र अस्ति। अष्टाङ्गहृदयम् अस्ति किम्? अष्टाङ्गहृदयं नास्ति, अष्टाङ्गसङ्ग्रहः अस्ति। अष्टाङ्गसङ्ग्रहः मास्तु, अष्टाङ्गहृदयम् आवश्यकम्। नमस्कारः, भैषज्यरत्नावली अस्ति किम्? भैषज्यरत्नावली अत्र अस्ति। धन्यवादः। भावप्रकाशः अस्ति किम्? भावप्रकाशः तत्र अस्ति। माधवनिदानम् आवश्यकं किम्? मास्तु, धन्यवादः। माधव, भवतः आवश्यकं किम्? माधवनिदानं मास्तु, एतत् पुस्तकं पर्याप्तं। धन्यवादः। स्वागतं। वयं सम्भाषणं श्रुतवन्तः। अधुना कानिचन वाक्यानि परिशीलयामः। नित्यजीवने किं किम् आवश्यकं, किं किं मास्तु इति अत्र सूचितमस्ति। वयं पश्यामः। समयपालनम् आवश्यकं। मधुरवचनम् आवश्यकं। सात्विकभोजनम् आवश्यकं। पठनम् आवश्यकं। पशुरक्षणम् आवश्यकं। वृक्षारोपणम् आवश्यकं। कार्यसमीक्षणम् आवश्यकम्। आयुर्वेदज्ञानम् आवश्यकम्। अञ्जनम् आवश्यकम्। हितभोजनम् आवश्यकम्। इदानीं किं किं मास्तु इति पश्यामः। अभक्ष्यं मास्तु। वञ्चनं मास्तु। मद्यपानं मास्तु। वृथा परिश्रमः मास्तु। क्लैब्यं मास्तु। हिंसा मास्तु। चिंता मास्तु। भारवहनं मास्तु। कृतघ्नता मास्तु। जृम्भावरोधः मास्तु। आवश्यकम् इत्यस्य पदस्य प्रयोगं त्रिषु लिङ्गेषु वयं कर्तुं शक्नुमः। यथा पुल्लिङ्गे आवश्यकः, स्त्रीलिङ्गे आवश्यकी, नपुंसके आवश्यकं। कतिचन उदाहरणानि परिशीलयामः। व्यायामः आवश्यकः। स्नेहः आवश्यकः। परिश्रमः आवश्यकः। विश्वासः आवश्यकः। आग्रहः आवश्यकः। उत्साहः आवश्यकः। चषकः आवश्यकः। सुधाखण्डः आवश्यकः इत्यादि।
स्त्रीलिङ्गे यथा निष्ठा आवश्यकी, निद्रा आवश्यकी, कृपा आवश्यकी, क्रीडा आवश्यकी, पूजा आवश्यकी, इच्छा आवश्यकी, प्रार्थना आवश्यकी, धारणा आवश्यकी, साधना आवश्यकी, माला आवश्यकी, लेखनी आवश्यकी इत्यादीनि। अधुना नपुंसकरूपाणि परिशीलयामः। पठनम् आवश्यकं, मननम् आवश्यकं, चिन्तनम् आवश्यकं, धर्माचरणम् आवश्यकं, संस्कृतप्रचारणम् आवश्यकं, भक्षणम् आवश्यकं, जलम् आवश्यकं, गृहम् आवश्यकम् इत्यादीनि उदाहरणानि। आवश्यकः इत्यस्य प्रयोगः त्रिषु वचनेषु अपि शक्यः। यथा चषकः आवश्यकः, चषकौ आवश्यकौ, चषकाः आवश्यकाः इति पुल्लिङ्गे। स्त्रीलिङ्गे त्रिषु वचनेषु संहिता आवश्यकी, संहिते आवश्यक्यौ, संहिताः आवश्यक्यः, लेखनी आवश्यकी, लेखन्यौ आवश्यक्यौ, लेखन्यः आवश्यक्यः। नपुंसके पुष्पम् आवश्यकं, पुष्पे आवश्यके, पुष्पाणि आवश्यकानि इत्येवं त्रिषु लिङ्गेषु त्रिषु वचनेषु तस्य प्रयोगः साध्यः। एवम् अस्मिन् पाठे आवश्यकं, मास्तु, पर्याप्तं, धन्यवादः, स्वागतम् इत्येतेषां पदानां कथं प्रयोगः करणीयः इति वयं ज्ञातवन्तः। धन्यवादः।